नमस्तर्वेभ्यः। भाषापाकः प्रथमः इत्यस्य अद्य षोडशः पाठः। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानेषु प्रकरणेषु अवशिष्टम् अन्तिमं प्रकरणं प्रयोगविचारः अस्य अद्य अध्ययनं प्रारभामहे। अस्मिन् प्रकरणे आहत्य 19 पाठाः सन्ति। प्रायेण 3-4 वर्गाः आवश्यकाः। भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः 61तमः पाठः कर्मणि प्रयोगस्य रूपाणि कथं भवन्ति इत्यस्मिन् विषये किञ्चित् प्रतिपादयति। तत्र सामान्यरूपेण जनैः कर्तरिप्रयोगः कर्मणिप्रयोगः एतयोर्मध्ये भेदः ज्ञायते. So this is a simple topic usually taught I think in shiksha or equivalent level. So तत्र रामः ग्रन्थं पठति इति कर्तरिप्रयोगः, रामेण ग्रन्थः पठ्यते इति कर्मणि प्रयोगः। तत्र कर्मणि प्रयोगे पठ्यते इत्यत्र यकारः श्रूयते। केवलं पठ इति धातोः विषये न, अपि तु सर्वेषामेव धातूनां विषये कर्मणि प्रयोगे विशिष्टेषु चतुर्षु लकारेषु य इति श्रूयते. So it is a common misunderstanding that karmani means there will always be ya across all the 10 lakaras. That's not correct. Kevalam chaturshu lakareshu lat lakaraha, lot lakaraha, lang lakaraha तथा च विधिलिंग लकारः एतेषु चतुर्षु एव लकारेषु धातोः य इति विकरण प्रत्ययः भवति। य इति विकरण प्रत्ययादनन्तरं केवलम् आत्मनेपदस्य एव प्रत्ययाः भवन्ति. So in a way, Karmani Prayoga is kind of simpler, and I'm starting with that. I'll be talking about this particular bullet throughout the class today. तत्र धातुः कस्मिन् गणे वर्तते इत्यस्य चिन्तनं नावश्यकम्. तत्र धातुः परस्मैपदी अस्ति उत आत्मनेपदी अस्ति उत उभयपदी अस्ति इत्यस्यापि चिन्तनं नावश्यकम्. यथा पठ इति परस्मैपदी धातोः य तदनन्तरं ते आत्मनेपदस्य लट्लकारस्य प्रथमपुरुष एकवचनस्य प्रत्ययः ते पठ्यते इति रूपं भवति. अनेनैव प्रकारेण कस्यापि गणस्य धातुः भवेत्. कृ इति अष्टमगणस्य धातुः अस्ति चेदपि क्रियते. ज्ञा इति नवमगणस्य धातुः अस्ति चेदपि ज्ञायते. दा इति तृतीयगणस्य धातुः अस्ति चेदपि दीयते. एकेनैव प्रकारेण रूपाणि सम्भवन्ति. एवमेव लोट् लकारे अपि तत्र य इति विकरणप्रत्ययः पठ्यताम् इति भवति. लङ् लकारे तत्र य इति विकरणप्रत्ययः अपठ्यत इति भवति. विधिलिङ् लकारे तत्र य इति विकरणप्रत्ययः पठ्येत इति भवति. आत्मनेपदी धातु मूलरूपेण यदि अस्ति तथापि तत्र प्रक्रियायां न भेदः. वन्द प्लस य प्लस ते वन्द्यते. एवमेव वन्द्यताम् अवन्द्यत वन्द्येत. अतः धातोः मूलं पदं किम्, नो चेत् धातुः कस्मिन् गणे वर्तते इत्यस्य ज्ञानं नावश्यकं कर्मणि प्रयोगस्य कृते. अतः कर्मणि प्रयोगः वस्तुतः सरलतरः अस्ति. वन्द इत्यस्यैव धातोः कर्तरिप्रयोगे वन्दते इति रूपं भवति. तत्रापि सः एव ते इति प्रत्ययः, परन्तु तत्र य इति न श्रूयते. सो वन्द्यते वर्सेस् वन्दते, वन्द्यताम् वर्सेस् वन्दताम्, अवन्द्यत वर्सेस् अवन्दत केवलं यकारः नास्ति. वन्द्येत वर्सेस् वन्देत इति रूपाणि अत्र य इति न श्रूयते. अतः अत्र कर्मणि प्रयोगस्य विषये नित्यं य इति भवति, आत्मनेपदं च भवति इति निर्णयः. अत्र अग्रे प्रश्नः नो चेत् संशयः कुत्र भवितुम् अर्हति इति चेत् चतुर्थगणस्य अपि विकरणं य इत्येव अस्ति. नृत्यति, दीव्यति अनेन प्रकारेण चतुर्थगणस्य रूपाणि भवन्ति. अतः चतुर्थगणस्य विषये यत्र आत्मनेपदी धातुः स्वीक्रियते तत्र चतुर्थगणस्य विकरणम् अपि य,
तत्र आत्मनेपदस्य अपि ते इति प्रत्ययः, कर्मणि प्रयोगः क्रियते चेदपि य एव विकरणं, तत्रापि ते इत्येव प्रत्ययः। अतः चतुर्थगणस्य आत्मनेपदिनः ये धातवः तेषां विषये कर्तरिप्रयोगे तथा च कर्मणि प्रयोगे रूपं समानं भवति. So this is the only place where one might end up in a confusion. In other places, the kartari forms and the karmani forms are not identical. चतुर्थगणस्य आत्मनेपदी धातुः यः अस्ति तस्य विषये विकरणं प्रत्ययः अपि समानः. So the underlying विकरण प्रत्यय is different. कर्मणि प्रयोगस्य विकरण प्रत्ययः यक् इति अस्ति. चतुर्थगणस्य विकरण प्रत्ययः श्यन् इति अस्ति. परन्तु इत्सम्यकवर्णानां लोपं कृत्वा य इत्येव तत्र श्रूयते. अतः उभयत्र य इत्येव विकरण प्रत्ययः. अतः कर्तरि रूपं कर्मणि रूपं समानं भवति. सन्दर्भं दृष्ट्वा by looking at the context तत्र प्रयोगस्य निर्णयः करणीयः. मन इति चतुर्थगणस्य आत्मनेपदी धातुः मन प्लस य प्लस ते मन्यते इति भवति. कर्तरि प्रयोगे अपि मन्यते. रामः मन्यते, अहं मन्ये, वयं मन्यामहे. कर्मणि प्रयोगे अपि सः एव शब्दः रामेण मन्यते, मया मन्यते, अस्माभिः मन्यते. Now right in this example you can see why karmani prayoga is easy. Ramaha manyate, this is kartari. Aham manye, vayam manyamahe, yuyam manyadve. Different verb forms come over there. कर्मणि प्रयोगे किम् अस्ति? रामेण त्वया युष्माभिः मया अस्माभिः भवता सर्वैः मन्यते. तत्र क्रियापदे परिवर्तनं न भवति. रूपनिर्माणे वाक्यनिर्माणे तत्र सौलभ्यं सारल्यं भवति. युध प्लस य प्लस ते युध्यते. रामः युध्यते इति कर्तरि प्रयोगः. रामेण युध्यते इति कर्मणि प्रयोगः. खिद प्लस य प्लस ते खिद्यते. रामः खिद्यते इति कर्तरि प्रयोगः. रामेण खिद्यते इति कर्मणि प्रयोगः. अनेन प्रकारेण कर्मणि प्रयोगे य इति विकर्ण प्रत्ययः तदनन्तरं च आत्मनेपदस्य प्रत्ययाः एव भवन्ति. यत्र चतुर्थगणस्य आत्मनेपदीनां धातूनां विषये द्वयोः अपि रूपयोः साधर्म्यं वर्तते, तत्र सन्दर्भं दृष्ट्वा कर्तरि प्रयोगः उत कर्मणि प्रयोगः इति निर्णयः करणीयः. अयमेव अस्य पाठस्य सारांशः. अस्मिन्नेव स्थले भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः 61तमः पाठः समाप्तः. भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः 62तमः पाठः. अस्य पाठस्य संक्षेपः कः इति चेत्, कोऽपि धातुः स्वीक्रियते चेत् कर्तरि प्रयोगे यथा तत्र दशलकाराः सन्ति, लट लिट लुट लृट इत्यादयः, अनेनैव प्रकारेण कर्मणि प्रयोगे अपि तत्र दशलकाराः सन्ति. प्रत्येकं लकारस्य कर्तरि रूपं सम्भवति, कर्मणि रूपं सम्भवति. अस्माकं जालपुटे सर्वाणि अपि रूपाणि स्थापितानि सन्ति. यथा कर्तरि प्रयोगे दशलकारेषु धातुरूपाणि वर्तन्ते, तथैव कर्मणि प्रयोगे अपि वर्तन्ते. उदाहरणरूपेण तत्र पाठे पठ इति धातोः रूपाणि केवलं प्रत्येकं लकारस्य प्रथमपुरुष एकवचनस्य कर्तरि रूपं तथा च कर्मणि रूपं पाठे दत्तमस्ति. एतानि सर्वाणि अपि 20 रूपाणि स्मरणे स्थापनीयानि. लट् लकारस्य पठति कर्मणि प्रयोगे पठ्यते. लिट् लकारे पपाठ कर्मणि प्रयोगे पेठे. कथं प्रयोगः? रामः पपाठ, रामेण पेठे. लुट् लकारे समानमेव रूपं भवति, पठिता पठिता. सन्दर्भं दृष्ट्वा तत्र कर्तरि प्रयोगः उत कर्मणि प्रयोगः इति ज्ञेयं. रामः पठिता, रामेण पठिता. परन्तु अत्र रामेण पठिता, मया पठिता, त्वया पठिता. अनेन प्रकारेण कर्मणि प्रयोगे तत्र परिवर्तनं न भवति. लृट् लकारे पठिष्यति, पठिष्यते.
लृट् लकारस्य विषये य इति विकरणप्रत्ययः न भवति. दिस श इज व्हाट यू सी रिपीटिंग अक्रॉस कर्तरि एंड कर्मणि. प्रत्ययाः तु सर्वत्र आत्मनेपदस्य एव सन्ति, तत्र भेदः नास्ति. य इति विकरणप्रत्ययः केवलं चतुर्षु स्थलेषु लट् लकारः, लोट् लकारः, लङ् लकारः तथा च विधिलिङ् लकारः, अन्यत्र य इति न श्रूयते. अतः लृट् लकारे पठिष्यति इत्यत्र श इति अस्ति. सः एव विकरणप्रत्ययः कर्मणि प्रयोगे अपि पठिष्यते. लोट् लकारे पठतु पठ्यताम्, लङ् लकारे अपठत् अपठ्यत, विधिलिङ् लकारे पठेत् पठ्येत, आशीर्लिङ् लकारे पठ्यात् पठिषीष्ट. This is one of the hard to remember and pronounce, but you know, this is only one form that you have to probably remember. Pathyat and pathishishta. Lrung lakarasya apathit and apathi. Ramaha apathit. Ram studied. Ramena apathi. The study was done by Rama. लृङ् लकार अपठिष्यत् अपठिष्यत. अनेन प्रकारेण एतानि 20 रूपाणि तत्र पाठे उक्तानि वर्तन्ते. तदनन्तरम् अस्मिन्नेव पाठे लट् लकारस्य विषये यानि कानि नवरूपाणि सन्ति. पठ्यते पठ्येते पठ्यन्ते, पठ्यसे पठ्येथे पठ्यध्वे, पठ्ये पठ्यावहे पठ्यामहे. एतेषां नवानाम् अपि रूपाणां कर्मणि प्रयोगे वाक्ये कथम उपयोगः भवति इत्यस्मिन् विषये काचित् चर्चा कृता वर्तते. सरलः एव विषयः. कर्तरि प्रयोगे किं भवति? क्रियापदस्य पुरुषः प्रथमपुरुषः उत मध्यमपुरुषः उत उत्तमपुरुषः. अयं पुरुषः कर्तृपदस्य आधारेण स्वीक्रियते. रामः अस्ति चेत् पठति. त्वम् इति शब्दस्य योगे पठसि. यूयम् इति शब्दस्य योगे पठथ. अनेन प्रकारेण यः कर्ता अस्ति तं दृष्ट्वा क्रियापदस्य निर्णयः भवति. तत्र कर्मपदस्य क्रियापदेन सह सम्बन्धः नास्ति. रामः गीतां पठति, रामः पुस्तकं पठति, रामः ग्रन्थान् पठति. तत्र पुल्लिङ्गं भवेत्, स्त्रीलिङ्गं भवेत्, एकवचनं भवेत्, बहुवचनं भवेत्, क्रियापदे भेदः न जायते. कर्मणि प्रयोगे the same thing gets flipped and the kriyapada now depends completely on the karmapada. कर्मणि प्रयोगे क्रियापदस्य पुरुषः क्रियापदस्य वचनं कर्मपदम् अनुसृत्य विधीयते. अतः कर्मणि प्रयोगे मध्यमपुरुषस्य कदा प्रयोगः करणीयः? अंडरस्टैंड दिस पॉइंट. कर्तरि प्रयोगे कर्ता यदि त्वं, युवां, यूयम् इत्येतेषु कश्चन अस्ति तर्हि मध्यमपुरुषः प्रयुज्यते. कर्मणि प्रयोगे कर्मपदं त्वं, युवां, यूयम् इत्येतेषु किंचन अस्ति चेत् तत्र मध्यमपुरुषः प्रयुज्यते. अतः कर्मपदं युष्मद् सर्वनाम्नः रूपम् अस्ति चेत् क्रियापदं मध्यमपुरुषे प्रयुज्यते. उदाहरणं पश्यामः. गुरुः त्वाम् आह्वयति. द टीचर कॉल्स यू. गुरुः इति कर्ता प्रथमायाम् अस्ति. त्वाम् इति त्वं शब्दस्य द्वितीया एकवचनं तत्र द्वितीयायां विद्यते. आह्वयति इति कर्तरि प्रयोगः. दिस इज अ कर्तरि स्टेटमेंट. once it gets converted to कर्मणि, आह्वयति इत्यस्य स्थाने आहूय. दिस इज अ फ्रैगमेंट. आहूय तत्र अग्रे प्रत्ययः प्रयोक्तव्यः. तत्र त्वाम् इत्यस्य स्थाने प्रथमायाः एकवचनं त्वाम्, गुरुः इत्यस्य स्थाने तृतीयायाः एकवचनं गुरुणा. इदानीं कर्मपदं त्वम् इति अस्ति. अतः अत्र मध्यमपुरुषः प्रयोक्तव्यः. यत्र यत्र कर्मपदं युष्मत् सर्वनाम्नः रूपमस्ति तत्र तत्र क्रियापदं मध्यमपुरुषे प्रयोक्तव्यम्. आहूयसे इति मध्यमपुरुषस्य एकवचनम् अत्र प्रयुक्तम्. दुष्टाः युष्मान् निन्दन्ति.
दुष्टाः इत्यस्य कर्मणि प्रयोगे दुष्टैः, the karta always goes in the tritiya. The karma comes in prathama. युष्मान् इत्यस्य स्थाने यूयम्. इदानीं यूयम् इति त्वं सर्वनामशब्दस्य बहुवचनम् अस्ति, अतः तत्र मध्यमपुरुषस्य बहुवचनं निन्द इति धातोः विषये प्रयोक्तव्यम्. दुष्टैः यूयं निन्द्यध्वे. निन्द्यते, निन्द्येते, निन्द्यन्ते, निन्द्यसे, निन्द्येते, निन्द्यध्वे. This निन्द्यध्वे comes over here. एवमेव कर्मपदम् अस्मद् सर्वनाम्नः रूपमस्ति चेत् क्रियापदस्य उत्तमपुरुषे प्रयोगः भवति. सः मां सूचयति, तेन अहं सूच्ये. माम् इत्यस्य अहम् इति भवति, अतः उत्तमपुरुषस्य एकवचनं सूच्ये इति भवति. व्याघ्रः अस्मान् पश्यति. व्याघ्रेण वयम्. अस्मान् इत्यस्य स्थाने वयम् इति भवति. दृश्यामहे. अन्येषु स्थलेषु तु क्रियापदं प्रथमपुरुषे एव प्रयोक्तव्यं. सा भवन्तं वदति, तया भवान् उद्यते. भवन्तम् इत्यस्य स्थाने भवान्, वदति इत्यस्य कर्मणि प्रयोगे उद्यते इति रूपम्. त्वं जनान् कथयसि. त्वया जनाः. जनान् इत्यस्य स्थाने जनाः बहुवचने अस्ति, अतः कथयसि इत्यस्य स्थाने कथ धातोः कर्मणि प्रयोगे लट् लकारस्य बहुवचनं कथ्यन्ते इति प्रथमपुरुषे प्रयोगः भवति. अनेन प्रकारेण कर्मपदं दृष्ट्वा तत्र क्रियापदस्य पुरुषः वचनम् इत्येतयोः निर्णयः करणीयः इति सर्वम् अस्य पाठस्य आशयः अस्ति. अत्रैव भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः 62तमः पाठः समाप्तः. भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः 63तमः पाठः भावे प्रयोगस्य विषये किञ्चित् स्पष्टीकरोति. So bhave prayoga and karmani prayoga go hand in hand. By the way, this word bhave, there is a surname in Maharashtra Marathi, very popular surname called Bhave. This bhave prayoga is not related to that. There was one student who told confidently one day that the person called Bhave invented such a prayoga, so it is called bhave prayoga. So not correct. Bhavaha iti shabdat bhave iti shabdah siddhyati. अतः भावे प्रयोगः तथा च कर्मणि प्रयोगः, these go hand in hand. तत्र भाव इत्यस्य अर्थः क्रिया नो चेत् एक्शन इत्येव भवति. धातोः अर्थः. यत्र क्रियापदेन धातोः अर्थः एव उच्यते, कर्मपदं कर्तृपदं च न उच्यते, तत्र भावे प्रयोगः अस्ति इति वदामः. अतः अत्र त्रयः प्रयोगाः के? कर्तरि प्रयोगः, कर्मणि प्रयोगः, भावे प्रयोगः. क्रमेण पश्यामः. कर्तरि प्रयोगः इत्युक्ते सः प्रयोगः यत्र क्रियापदेन कर्ता अभिधीयते. As I mentioned earlier, the kriyapada behaves like the karta. If the karta is in ekavachanam, kriyapadam is in ekavachanam. If the karta is युष्मत् सर्वनाम, क्रियापद goes in the मध्यम पुरुष. So रामः पाठं पठति. तत्र क्रियापदं स्वीकृत्य कः पठति, नो चेत् का पठति, नो चेत् किं पठति इति प्रश्नः क्रियते चेत् रामः इति उत्तरं तत्र लभ्यते. So a kaha question on the verb form returns the karta, that is the kartari prayoga. रामः पाठं पठति, कः पठति, रामः पठति. The answer will lead you to the कर्ता. अतः कर्तरि प्रयोगे क्रियापदं कर्तारम् अनुसरति. रामः पठति, रामौ पठतः, रामाः पठन्ति. एवमेव प्रकारेण त्वं पठसि, वयं पठामः इति प्रयोगाः भवन्ति. The flip side is the कर्मणि प्रयोग.
कर्मणि प्रयोगे क्रियापदेन कर्म अभिधीयते, रामेण पाठः पठ्यते. Use the same trick. Kaha pathyate? Ramaha pathyate iti nasti. Because Rama is not even in the prathama. Kaha pathyate? What is being read? Pathaha pathyate. So pathati means reads. Pathyate means is being read. So what is being read? Pathaha pathyate. Atah tatra कर्मणि प्रयोगे क्रियापदम कर्मपदम इत्युक्ते कर्म अनुसरति. पाठः पठ्यते, पाठौ पठ्येते, पाठाः पठ्यन्ते इति कर्मणि प्रयोगः. The third prayoga, bhave prayoga, is closely linked with the karmani prayoga because it is nothing but the version of the karmani prayoga without the karma pada. Understand this point. प्रत्येकं क्रियायाः कर्ता अवश्यं भवति. तत्र यथा सकर्मकः अकर्मकः इति भेदः दृश्यते, तथा सकर्तृकः अकर्तृकः इति भेदः नास्ति. Every action will have a karta compulsory. So kartari prayoga is not a problem at all. If you see a verb, you ask a question, you will immediately go to the karta. परंतु कर्मपदस्य विषये तादृशं नास्ति. कर्मपदस्य विषये सकर्मकाः धातवः सन्ति, द्विकर्मकाः अपि धातवः सन्ति, अकर्मकाः धातवः सन्ति. अतः प्रत्येकं क्रियायाः कर्तृपदं भवति इति आवश्यकं, परन्तु प्रत्येकं क्रियायाः कर्मपदं भवेद् एव इति न आवश्यकम्. अस्मिन् स्थले यदि कर्मपदम् एव नास्ति, अकर्मकः धातुः हसति वर्धते इति अस्ति, कर्मपदमेव न वर्तते, तर्हि क्रियापदेन कर्मपदस्य अभिधानं कथं संभवति? नैव संभवति. तस्मिन् स्थले कर्मणि प्रयोगः नैव शक्यः. If you do not have the karma, the kriya pada cannot point to a non-existing entity, and then you cannot have a karmani prayoga. So the alternative for such verbs is the bhave prayoga. So this distinction needs to be remembered always. Karma padam asti chet karmani prayogaha. Karma padam nasti chet bhave prayogaha. Or even on a simpler level, सकर्मकः धातुः अस्ति चेत् कर्मणि प्रयोगः, अकर्मकः धातुः अस्ति चेत् भावे प्रयोगः. क्रियापदेन भावे प्रयोगे क्रियायाः भावः, it cannot indicate the karta. There is no karma, so forget about indicating karma, and there is no provision in Sanskrit to indicate any other karakas. So there are many karakas, karta, karma, karana, adhikarana, ampadana, sampradana, and so on. But there is no provision in Sanskrit where a lakara pratyaya can indicate any other karakas. It can either indicate the karta or it can indicate the karma. There is no third karaka possible. Now, karta represents kartari prayoga. यदि कर्मपदमेव नास्ति, तर्हि कर्मणि प्रयोगस्य इक्विवेलेंट कः अन्यः प्रयोगः इति चेत् भावे प्रयोगः. तत्र क्रियायाः भावः अभिधीयते, रामेण हस्यते. अत्र कः हस्यते इत्यस्य उत्तरं न संभवति. अगेन कः हसति इत्यस्य उत्तरं रामः, परन्तु कः हस्यते, what laughing is being done, that does not make any sense. अतः तत्र उत्तरं न संभवति. हस्यते इत्यनेन क्रियापदस्य भावः एव निर्दिश्यते. Because there is no karma pada, you cannot create forms in dvivachanam or bahuvachanam or madhyama purusha or uttama purusha. It won't make any sense. Ataha bhave prayoge kriyapadam nityam prathama purushasya ekavachane eva bhavati. Ramena hasyate, sarvaihi hasyate, tvaya maya asmabhihi cha hasyate. Sarvatra the first
lat lakara prathama purusha ekavachana is used. For each lakara there will be corresponding one form. So ramena ahasyata, ramena hasyatam, ramena hasyet, प्रत्येकं लकारस्य प्रथमपुरुष एकवचनस्य रूपं तत्र सम्भवति. अतः कर्मणि प्रयोगः तथा च भावे प्रयोगः इत्येतयोः मध्ये केवलम् अयं भेदः. Therefore, in grammar, we usually don't separate karmani and bhave at all. We club them together, and the word that we use is bhava karma prayoga. So either there is a kartari prayoga or there is a bhava karma prayoga. Bhava karma prayoga means sakarmaka dhatunam vishaye karmani prayogaha, akarmaka dhatunam vishaye bhave prayogaha. तत्र रूप निर्माणे नो चेत् वाक्य निर्माणे कोऽपि भेदः न वर्तते. सकर्मक धातूनां विषये भावकर्म प्रयोगः यदा प्रयुज्यते तदा तस्यैव कर्मणि प्रयोगः इति नाम दीयते. अकर्मक धातूनां विषये भावे प्रयोगः इति नाम दीयते. Now there is only one small point to be remembered. सकर्मक धातवः अपि कुत्रचित् कर्मपदं विना प्रयुक्ताः दृश्यन्ते. पठति इति सकर्मकः धातुः, रामः ग्रन्थं पठति इति कर्मपदेन सह वाक्यम् अस्ति, परन्तु कुत्रचित् रामः पठति इत्येव वाक्यं दृश्यते. इदानीम् अस्य परिवर्तनं रामेण पठ्यते इति भवति. रामः पठति, there is no कर्मपद, so you just fall back to प्रथम पुरुष एकवचनं रामेण पठ्यते. अयं कर्मणि प्रयोगः उत भावे प्रयोगः? रामेण पठ्यते इत्यत्र अस्य वाक्यस्य कर्मणि प्रयोगः अस्ति इति वक्तव्यम् उत भावे प्रयोगः अस्ति इति वक्तव्यम्? अयं प्रश्नः अत्र उदेति. कुत्रचित् सकर्मकधातवः कर्मपदं विना प्रयुक्ताः दृश्यन्ते. तत्र किं करणीयं? सन्दर्भः द्रष्टव्यः. कर्मपदस्य विवक्षा यदि अस्ति तर्हि तत्र कर्मणि प्रयोगः. कर्मपदस्य विवक्षा नास्ति. हितान्नयः संशृणुते स किं प्रभुः. We studied this example. अविवक्षा अस्ति चेदपि सकर्मक धातुः अकर्मक रूपेण प्रयुज्यते. अतः कर्मपदस्य विवक्षा अस्ति चेत् कर्मणि प्रयोगः, नो चेत् भावे प्रयोगः. रामेण पठ्यते इत्यत्र कर्म विवक्षा अस्ति if the context or if the intention रामेण ग्रन्थः पठ्यते वा इति प्रश्ने कृते आम् रामेण पठ्यते इति उत्तरं दीयते. तर्हि तत्र कर्म विवक्षा अस्ति. The person asking the question asked whether Rama is reading the book and the answer was yes, he is reading. अतः आम् रामेण पठ्यते इत्यस्मिन् वाक्ये यद्यपि ग्रन्थः इति शब्दः नास्ति तथापि तत्र तादृशः सन्दर्भः अस्ति. अतः तत्र कर्मपदम् अध्याह्रियते. अतः तत्र कर्मणि प्रयोगः अस्ति. As another example, if the say father asks mother, Ramena kridyate uta likhyate uta shayyate uta pathyate. What is Ram doing? Is he playing, reading, sleeping, or whatever, writing? Mata kim vadati? Ramena pathyate. Atra karma padasya vivaksha nasti. The father is not interested in knowing what Rama is reading. All that he is interested in knowing is whether Rama is playing or sleeping or reading. Atah tatra रामेण पठ्यते इत्यत्र कर्मपदस्य विवक्षा नास्ति. अतः तत्र भावे प्रयोगः. अनेन प्रकारेण सकर्मकधातूनां यदा कर्मपदं विना प्रयोगः कृतः दृश्यते तत्र विवक्षा अस्ति चेत् तस्य अभिधानं कर्मणि प्रयोगः इति, विवक्षा नास्ति चेत् तस्य अभिधानं भावे प्रयोगः इति. रूपाणि तु सर्वत्र समानानि एव भवन्ति. अयं सर्वः आशयः अत्र अस्मिन् पाठे चर्चितः अस्ति. अत्रैव भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः 63तमः पाठः समाप्तः. भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः 64तमः, 65तमः, 66तमः च पाठः.
एतेषु त्रिषु पाठेषु मिलित्वा भावकर्म प्रयोगे इत्युक्ते भावे प्रयोगे नो चेत् कर्मणि प्रयोगे रूपं कथं सिद्ध्यति, तत्र कः आदेशः, कः आगमः, किं परिवर्तनं भवितुम् अर्हति, तस्मिन् विषये विस्तरेण चर्चा कृता अस्ति. One of the most important topics of Bhashapaka book. In these three topics, we will learn how to create the karmani forms of various verbs. तत्र कर्तरि प्रयोगे गणं दृष्ट्वा पदं दृष्ट्वा निर्णयः क्रियते. कस्य गणस्य धातुः अस्ति इति दृष्ट्वा तत्र गणविकरणः भवति, कस्य पदस्य धातुः अस्ति इति दृष्ट्वा तत्र परस्मैपदस्य आत्मनेपदस्य वा प्रत्ययाः भवितुम् अर्हन्ति. परन्तु कर्मणि प्रयोगे तादृशाः नियमाः न सन्ति. कर्मणि प्रयोगे नित्यं यक इत्युक्ते य इति विकरणप्रत्ययः भवति. केवलं लट् लकारस्य एव रूपाणाम् अत्र अध्ययनं क्रियते. अन्येषां लकाराणां भिन्नाः नियमाः सन्ति, तेषाम् अध्ययनम् अत्र नावश्यकम्. केवलं लट् लकारस्य एव एतेषु त्रिषु पाठेषु अध्ययनं भविष्यति. तत्र लट् लकारस्य रूपनिर्माणार्थं य इति प्रत्ययः भवति. तदनन्तरम् अन्यः गणविशिष्टः प्रत्ययः से नु और नो ना किमपि अन्यद् न भवति. परन्तु अस्य यक् प्रत्ययस्य विषये धातुषु किञ्चित् परिवर्तनं भवति. So very well captured and documented rules are there and very systematic approach can be seen. Please make sure to remember all these rules and it will be extremely useful for your Sanskrit studies in general. तस्य मुख्याः नियमाः अत्र अस्माभिः दृश्यन्ते. इतोपि केचन नियमाः सन्ति, परन्तु भाषापाकः इत्यस्मिन् पुस्तके ये नियमाः तत्र परिगणिताः वर्तन्ते तेषाम् एव मया अत्र उपस्थापनं कृतम् अस्ति. All the rules are not being discussed. Do not think that this is everything. This is just the tip of the iceberg. But whatever is presented over here is still extremely useful. तत्र सर्वप्रथमं किं ज्ञेयमिति चेत् कर्मणि प्रयोगे धातोः अन्तिमः वर्णः द्रष्टव्यः. If you take a verb, what is the last letter of that verb? तस्य अनुषंगेन रूपस्य विषये केचन नियमाः सन्ति. विशिष्टरूपेण तत्र स्वरः यदि अन्ते विद्यते, आकारान्तधातुः, इकारान्तधातुः, ऊकारान्तधातुः, तर्हि तत्र विशेषाः नियमाः सन्ति. पश्यामः. आकारान्तधातवः दा इति अस्ति, स्था इति अस्ति, ज्ञा इति अस्ति, स्ना इति अस्ति. बहवः आकारान्ताः धातवः सन्ति. आकारान्तधातुषु there is a specific group of verbs येषां विषये ईकारादेशः भवति. A handful of words have been documented by Panini. You need to remember them. दा इति धातुः अस्ति, तत्र दीयते ईकारादेशः भवति. धा इति अस्ति, तत्र धीयते. So ya will always come. Whether any transformation happens or not, ya is going to come. What else happens is what we are going to talk. So da ityasya sthane ikaradeshah, so di akarasya ikarah. Similarly, ma ityasya sthane mi, stha ityasya sthane sthi, pa ityasya sthane pi, ha ityasya sthane hi iti prakared ikaradesha bhavati. In the brackets, I have shown the kartari form. Outside the brackets, there is karmani form. In the exam, a guaranteed question will be that they will give the kartari form and will ask a karmani form, or they will give the karmani form and will ask the corresponding kartari form. Now you can see this shows the ease and the power of karmani form. For simple verbs da, dha, ma, stha, pa, ha, how many different forms you will have to remember if you go to Kartari Prayoga? Dadati, dattaha, dadati. Mati, mataha, manti. Tishtati. So sta becomes tishtha. Pa becomes piba. Ha, jahati. How many things you will remember? तस्य स्थाने यदि कर्मणि प्रयोगः क्रियते चेत् दीयते, धीयते, मीयते, स्थीयते, पीयते, हीयते समानप्रकारेण रूपं भवति. एतेषां धातूनां विषये ईकारादेशः भवति.
अन्येषां विषये किमपि परिवर्तनं न भवति। ज्ञा ज्ञायते, स्ना स्नायते, bring a y and you're done. या यायते। सो ज्ञा इत्यस्य कर्तरि प्रयोगे जानाति, स्ना इत्यस्य स्नाति, कर्मणि प्रयोगे तु समानप्रकारेण एव रूपं ज्ञायते, स्नायते, यायते. So these two rules capture all the akaranta dhatus. For a handful of akaranta dhatus, there is an ikara desha. For other dhatus, there is no transformation. Done. Agre. ह्रस्व इकारान्ताः धातवः, ह्रस्व उकारान्ताः धातवः, एतेषां विषये नित्यं दीर्घादेशः भवति। झि इत्यस्य जीयते इति भवति। शी पंचमगणस्य धातुः, शीयते इति भवति। अधि उपसर्गपूर्वकः इ इति धातुः द्वितीयगणस्य, अधीयते इति भवति। श्रू इत्यस्य श्रूयते इति भवति। स्तु इत्यस्य स्तूयते इति भवति। Look at the variations in the bracket for the kartari prayoga and you can see how karmani prayoga is easy. केवलम ईकारादेशे कृते रूपं सिद्ध्यति यत्र यत्र धातौ ह्रस्व इकारः नो चेत् ह्रस्व उकारः अस्ति। अत्र एकः एव विशेषः, शी इति धातोः विशेषरूपेण तस्य स्मरणे रूपं स्थापनीयं। तत्र शय्यते इति भवति, शीयते इति न भवति। अतः शी इति धातोः विषये विशिष्टं रूपं शय्यते इति भवति। अग्रे अस्ति दीर्घ इकारान्ताः, दीर्घ ओकारान्ताः च धातवः. So we did the ह्रस्व version, now there is a दीर्घ version. Very simple. किमपि परिवर्तनं न भवति. क्री क्रियते, नी नीयते, भू भूयते. So keep the dhatu as it is, add a y and add te. धू धूयते, सू सूयते. अग्रे अस्ति ऋकारान्ताः धातवः. ऋकारान्तेषु धातुषु तत्र नियमद्वयं वर्तते. Just like the akaranta dhatus, here are two cases. ऋकारन्त धातुषु, understand this. धातोः आदौ यदि संयोगः वर्तते, if the first letter of the dhatu itself is a conjunct letter, so smru इति अस्ति, स प्लस म. धातोः आदौ संयोगः वर्तते चेत् ऋकारस्य स्थाने अर् आदेशः भवति. स्मृ becomes smaryate. So you get rid of ru and you add ar over there. So smaryate. Vru, ha plus va. There is a sanyoga. Bharyate. Svru, swaryate. Dhru, dhwaryate. Stru, staryate. Get rid of ru and add ar. Star and then ya and te. Staryate. Spru, sparyate. अनेन प्रकारेण धातोः आदौ संयोगः अस्ति चेत् ऋकारस्य स्थाने अर् इति भवति. धातोः आदौ संयोगः नास्ति चेत् ऋकारस्य स्थाने री इति भवति. So kru, there is no sanyoga, it's just ka and ru. Ru is a swara, so kru is not called a sanyoga. Ka is a vyanjana, ru is a swara, so kru. Tatra sanyogah nasti. Atah kru becomes kriyate. Rukarasya sthane ri iti bhavati. So ka, and instead of pronouncing ru, you pronounce ri. Kriyate. Dhru dhriyate. Ru riyate. Dhru driyate. Sru sriyate. Vru vriyate. Simple. केवलं तत्र द्वयोः धातवोः विषये विशेषरूपेण स्मरणं करणीयं. जागृ टू स्टे अवेक इति धातुः अस्ति चेत् जागर्यते, स्पेशल केस, जागर्यते. एंड रु इति धातुः अस्ति चेत् अर्यते. दीज आर द ओनली टू स्पेशल केसेस. जागृ इत्यस्य जागर्यते इति भवति, रु इत्यस्य अर्यते इति भवति. अन्यत्र सर्वत्र संयोगः अस्ति चेत् अर्, संयोगः नास्ति चेत् रि इति ह्रस्व ऋकारान्त धातवः. दीर्घ ऋकारान्त धातवः ये सन्ति
तत्र ऋकारस्य स्थाने ईर इति आदेशः भवति। दीर्घ इकारः एंड देन र। ह्रस्व ऋकारान्त धातूनां विषये अर इति आसीत्, दीर्घ ऋकारान्त धातूनां विषये ईर इति भवति। तृ तीर यते, don't forget y amongst all these things. घृ गीर यते, ह्रु कीर यते, stru stir yate. You see, those of you who thought that Karmani Prayoga was like a beast or something, I'm sure your concepts are going to be overturned today. Karmani Prayoga is the simplest Prayoga in Sanskrit language, significantly simpler than Kartari Prayoga. Agre gacchamaha. Ekaranta dhatuhu, aikaranta dhatuhu, okaranta dhatuhu, aukaranta dhatuhu. Same rule for all of them. So gai iti asti, dhe iti asti, do iti asti, so iti asti. Samanah eva niyamah. Tatrapi niyamadvayam vartate. केषुचन धातुषु अन्तिमवर्णस्य ईकारादेशः भवति. So again a list of dhatus that has to be remembered. Gai becomes giyate. So becomes siyate. Dhe becomes dhiyate. Dai becomes diyate. Me becomes miyate. Do becomes diyate. The whatever letter A, I, O, Au gets converted into dirgha ikara. In all other cases, the last letter is converted into akara. So for special cases, it is ikara. For others, it is akara. Trai, आकारः भवति, त्रायते. अयं धातुः चतुर्थगणस्य आत्मनेपदी धातुः अस्ति, अतः लट् लकारस्य रूपं कर्तरि प्रयोगे कर्मणि प्रयोगे च समानमस्ति. त्रायते. ग्लै ग्लायते, आकारः भवति. ध्यै ध्यायते. म्लै म्लायते. So 2 slides and all the swaranta dhatus are completely covered. आकारः अस्ति, तस्य स्थाने कुत्रचित् ईकारादेशः कुत्रचित् परिवर्तनं न भवति. ह्रस्व इकारः तस्य दीर्घादेशः, दीर्घ इकारः परिवर्तनं न भवति. ह्रस्व उकारः तस्य दीर्घादेशः, दीर्घ उकारः तस्य परिवर्तनं न भवति. ऋकारः अस्ति चेत् कुत्रचित् इत्युक्ते आदे संयोगः अस्ति चेत् अर, संयोगः नास्ति चेत् रि. दीर्घ ऋकारान्त धातुषु ईर, एकारान्त ऐकारान्त ओकारान्त औकारान्त धातुषु कुत्रचित् ईकारादेशः अन्यत्र आकारादेशः. दैट्स ऑल. अनेन प्रकारेण कर्मणि प्रयोगे धातोः अन्ते स्वरः विद्यते चेत् एते सर्वे नियमाः सन्ति. अग्रे विद्यमानाः केचन नियमाः व्यञ्जनान्त धातूनां विषये सन्ति. तत्र किञ्चित् काठिन्यम् अस्ति, but not as complex as कर्तरि प्रयोग. This is significantly simpler. केषाञ्चन धातूनां विषये one specific transformation called samprasaranam takes place. केषाञ्चन विशिष्टानां धातूनां विषये, and this has to be memorized, केषाञ्चन विशिष्टानां धातूनां विषये samprasaranam भवति. What is samprasaranam? Yakarasya ikare parivartanam. A y letter occurring anywhere, not necessarily at the end, occurring anywhere, getting converted into ikara is called samprasaranam. Those of you who have studied a little bit might understand that this is the reverse operation of yanadesha. Yanadesha ityatra kim bhavati? Ikarasya sthane yakarah bhavati. Iti plus api इत्यत्र इकारस्य स्थाने यकारः इत्यपि. The reverse of yanadesha. यकारस्य स्थाने इकारः. This is called samprasaranam. यकारस्य स्थाने इकारे परिवर्तनं यथा यज इति धातुः अस्ति. यकारस्य स्थाने इकारः भवति, इज्यते इति रूपं भवति.
व्ये इति धातुः अस्ति, so this is actually swaranta, but it's a special case, so it's written over here. व्ये इति धातुः अस्ति, तत्र वीयते इति भवति। यकारस्य स्थाने ईकारः, तदनन्तरं दीर्घः अपि भवति, वीयते इति भवति। वकारस्य स्थाने उकारः इत्यस्य नामपि सम्प्रसारणम्. So y getting converted into e or v getting converted into u, that is also called samprasaranam. So vap ityasya upyate, v becomes u. Vah ityasya uyyate, v becomes u. Vas ityasya ushyate, v becomes u. Vad ityasya udyate, v becomes u. वच इत्यस्य उच्यते, सो वद इत्यस्य कर्मणि प्रयोगे उच्यते इति न भवति, वच इत्यस्य उच्यते, व बिकम्स उ. स्वप इत्यस्य सुप्यते, व becomes उ, so s plus u becomes su, सुप्यते. And finally ve, special case, hूयते. These are a few things that need to be remembered. रेफस्य ऋकारे परिवर्तनम अपि संप्रसारणम. So samprasaran is actually three things. Yakarasya ikare parivartanam, vakarasya ukare parivartanam, रेफस्य ऋकारे परिवर्तनम. So प्रच्छ इत्यस्य ऋकारः भवति पृच्छ्यते, ग्रह ऋकारः भवति गृह्यते. अनेन प्रकारेण केषाञ्चन विशिष्टानां धातूनां विषये संप्रसारणं भवति. This is the only small rule that needs to be memorized. The second rule, again, it should be memorized, but it is very simple. केषाञ्चन विशिष्टानां धातूनाम् अन्तिम नकारस्य आकारादेशः विकल्पेन भवति. खन इति अस्ति, either you can say khanyate or you can convert it into akara and say khayate. Na is converted into a. Na, the letter na is converted into a. Then you do a savarna dirgha. Kh plus a becomes kha. So khayate or khanyate. Tana ityasya tayate or tanyate. Jana इत्यस्य जायते और जन्यते. सर्वेषु अपि एतेषु रूपेषु नकारस्य विकल्पेन आकारादेशः भवति. So simple actually, only 3 or 4 धातुस need to be remembered. तन इत्यस्य तायते और तन्यते, जन इत्यस्य जायते और जन्यते, खन इत्यस्य खायते और खन्यते. The third and the last rule, again very easy to remember, केषाञ्चन धातूनां कर्मणि रूपम् अन्य धातु सदृशं भवति. The dhatu is one, but the karmani form is like another dhatu. Only 3 examples need to be remembered. Assa iti dhatuः अस्ति, तस्य कर्मणि प्रयोगे भू इति धातु सदृशं रूपं भवति. अस्य इत्यस्य भूयते इति भवति. कः अर्थः? भू धातोः कर्मणि रूपाणि तथा च अस धातोः कर्मणि रूपाणि. कर्मणि इत्युक्ते भाव कर्म बोथ. Bhu dhatu is actually akarmaka. So karmani rupani is not the correct word, but we just use a common phrase called karmani rupani. So bhu iti dhatoho yani karmani rupani, tani eva asa dhatoho rupani. Evameva bru ityasya uchyate iti bhavati. उच्यते इति वस्तुतः वच इति धातोः रूपमस्ति, सम्प्रसारणं भवति इति दृष्टं. तत्र वच इति धातोः यानि रूपाणि तानि एव ब्रू धातोः रूपाणि. ह्या इति कश्चन धातुः अस्ति, ख्या इति धातोः यानि रूपाणि तानि एव चक्ष इति धातोः रूपाणि. So there are 3 dhatus which completely get converted to another version or another dhatu, and then the original dhatu, the trace of that is also lost. All the forms are like the other dhatu. So the 3 important rules in the halanta section. Swaranam vishaye tu kechana niyamaha drishtaha. तद भिन्नानां धातूनां विषये त्रयः मुख्याः नियमाः. The first rule was संप्रसारणम. The second rule is vikalpena akaradeshaha. The third rule is verbatim transformation of one dhatu into another.
एतान् नियमान् विहाय अन्येषां धातूनां विषये किमपि परिवर्तनं न भवति, केवलं य इति तत्र योजनीयः। खाद खाद्यते, निन्द निन्द्यते, धाव्यते, रक्षते, पच्यते, लभ्यते, वन्द्यते, आप्यते, ब्ला ब्ला ब्ला। अनेन प्रकारेण अन्येषां धातूनां विषये य इति एव योजनीयः। स्पेसिफिकली फॉर द 10th गण णिच् एंड सो ऑन डज नॉट कम। णिच् इति प्रत्ययस्य तत्र प्रयोगः न कृतः दृश्यते, but that component is not discussed in Bhasha Paka, so we can keep that aside. Whatever rules have been taught over here, please make sure to thoroughly study and memorize these rules. कर्तरि प्रयोगाणाम् अपेक्षया कर्मणि प्रयोगः किमर्थं सरलः इत्यस्य अत्र उत्तरमस्ति। एतान् सर्वान् नियमान् विहाय अन्यः आदेशः न संभवति। So in Kartari Prayoga, there are bunch of adeshas told. Gama becomes gacchati, Drusha becomes pashyati, Yama becomes yachchati, and so on. Tadrishaha adeshaha karmani prayogasya vishaye na bhavanti. So Gama gamyate, Drusha drishyate, Yama yamyate, Pa pibyate iti na bhavati, piyate, Ghra ghrayate. So you don't need to remember any kind of conversion. Isha becomes ishyate, stha becomes sthiyate, jna becomes jnayate. Even a simple verb like vrudha, that gets converted to vardha. So that is a transformation. Even these kind of transformations are not there. Vrudha ityasya vruddhyate ityeva bhavati. Anena prakarena atra uktaha ye kepi niyamaha tan sarvan vihaya. And there are a few more, a handful of rules, but please keep them aside. Whatever is told right now is sufficient for you. एतानि नियमान् विहाय अन्यत्र किमपि परिवर्तनं न भवति। अनेन प्रकारेण बहूनां धातूनां कर्मणि प्रयोगे भावे प्रयोगे वा रूपाणि कथं भवन्ति इति सर्वम् अस्मिन् पाठे स्पष्टीकृतमस्ति. So as I mentioned, this 3 lessons are probably one of the most important set of lessons in the Bhasha Paka book. If you understand these thoroughly, your knowledge or your ability to speak Karmani Prayoga will increase phenomenally. Anena prakarena atra etesham sarvesham chintanam kritam asti. Very useful 3 lessons. Atraiva Bhasha Pakah Prathamah इत्यस्मिन् पुस्तके पाठिताः चतुष्षष्टितमः पञ्चषष्टितमः षट्षष्टितमः च सर्वे पाठाः समाप्ताः। भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः सप्तषष्टितमः अष्टषष्टितमः च पाठः कर्तरि प्रयोगः सरलः उत भावकर्म प्रयोगः सरलः इत्यस्मिन् विषये किञ्चित् प्रतिपादयति. So this is actually a controversial topic and human opinion actually plays a lot of role over here. Personally for me, I always prefer Karmani Prayoga over the Kartari Prayoga. You might have noticed it while I teach, or if not, start noticing it from now onwards. But let's be unbiased and talk about this topic. वाक्यस्य संदर्भं वक्तुः इच्छां च अनुसृत्य, the intention of speaking. वाक्यस्य संदर्भं इच्छां च अनुसृत्य कुत्रचित् कर्तरि प्रयोगः कुत्रचित् भाव प्रयोगः सरलतरः अस्ति. कानि उदाहरणानि? यत्र क्रियायाः प्राधान्यमस्ति. When you want to ask, for example, the father asks, did he read or did he write or did he sleep? क्रियायाः प्राधान्यमस्ति. नो चेत् कर्मपदस्य प्राधान्यमस्ति. यत्र कर्तृपदस्य निर्देशः आवश्यकः तत्र भावकर्मप्रयोगः सरलतरः. So कार्यं कृतं वा? Is the work done? So who did the work is secondary. Is the work done? पाठः पठितः वा? श्रूयते वा सम्यक्? अत्र सर्वत्र कर्मणि प्रयोगः अस्ति. आगम्यताम्, welcome. Very beautiful phrases in Sanskrit. Please come. Agamyatam. Please have a seat. Asyatam. Please take a look. Drishyatam. Please listen. Shruyatam. So atra kriyayaः प्राधान्यमस्ति. एकः मनुष्यः आगच्छति चेदपि आगम्यताम् इति वक्तुं शक्यते.
बहवः जनाः आगच्छन्ति चेदपि आगम्यताम् इत्येव वक्तुं शक्यते. सो आगम्यताम्, आस्यतां, दृश्यतां, श्रूयतां, सुखेन भुज्यताम्, ईट् हैप्पीली, अवश्यं गम्यताम्. अनेन प्रकारेण यत्र क्रियायाः प्राधान्यमस्ति, कर्तृपदस्य निर्देशः नावश्यकः, तत्र भावकर्मप्रयोगः सरलतरः अस्ति. द्वितीय, तृतीय, पंचम, सप्तम, अष्टम गणस्य धातूनां कर्तरि रूपाणि क्लिष्टानि सन्ति. यस्टरडे वी सॉ विष धातोः कथं भवति. तेषां स्थाने भावकर्मप्रयोगः सरलतरः. राजा धनं ददाति, नो चेत् राजानः धनं ददति. सो ददति इति बहुवचने, ददाति इति एकवचने. तस्य स्थाने राज्ञा धनं दीयते, राजभिः धनं दीयते इति प्रयोगः सरलतरः अस्ति. विधिलिंग लकारस्य प्रयोगः करणीयः चेत् तस्य स्थाने तव्य तथा अनियर एतौ प्रत्ययौ, these are the bhava karma pratyayas. So not just the lakaras, some pratyayas can also be used in the karmani prayoga. Tavya and aniyar, these are easier to speak than the vidhiling lakara. Bhavantah patheyuhu, bhavadbhihi pathaniyam. Ramah dadyat, ramena datavyam. अनेनैव प्रकारेण लङ् लकारे क्तवतु प्रत्ययस्य अपेक्षया क्त प्रत्ययः सरलतरः अस्ति. बालः ग्रन्थं पठितवान्, तस्य स्थाने बालेन ग्रन्थः पठितः. Why? Because half of the students will fail when it goes to द्विवचनम and बहुवचनम. बालौ ग्रन्थौ पठितवन्तौ, बालाः ग्रन्थान् पठितवन्तः, तस्य स्थाने बालेन ग्रन्थौ पठितौ, बालैः ग्रन्थाः पठिताः. अनेन प्रकारेण प्रयोगः भवितुम् अर्हन्ति. अतः प्रायेण बहुत्र कर्मणि प्रयोगः एव सरलतरः अस्ति. कुत्रचित् तु कर्तरि प्रयोगः अपि सरलतरः अस्ति. यत्र पदार्थस्य लिङ्गज्ञानं न भवति, तत्र कर्मणि प्रयोगः क्लेशाय भवति. यथा विद्यालय इति शब्दस्य लिङ्गं यदि न ज्ञायते, तर्हि रामेण विद्यालयः गम्यते उत रामेण विद्यालयं गम्यते इति तत्र क्लेशः जायते, संशयः जायते. तादृशं रामः विद्यालयं गच्छति इत्यत्र पुल्लिङ्गे भवेत् नपुंसकलिङ्गे भवेत् तदेव रूपं, रामः विद्यालयं गच्छति. सो सामान्यरूपेण किं भवति, व्यवहारे कर्तृरूपेण राम, कृष्ण, सीता, गीता इत्येते शब्दाः ये प्रयुज्यन्ते, तेषां लिङ्गज्ञानं सामान्यरूपेण सर्वेषां मनसि अस्ति. अतः कर्तरि प्रयोगे प्रथमा विभक्तिरूपनिर्माणे राम, कृष्ण इत्येतेषां शब्दानां विषये क्लेशः नास्ति. कर्मत्वं तु भिन्नानां शब्दानां सम्भवति. विद्यालय इत्यस्य कर्मत्वं तत्र पुल्लिङ्गः उत नपुंसकलिङ्गः, मित्र इत्यस्य कर्मत्वम् अस्ति चेत् पुल्लिङ्गः उत नपुंसकलिङ्गः, गृह इत्यस्य कर्मत्वम् अस्ति चेत् पुल्लिङ्गः उत नपुंसकलिङ्गः. अनेन प्रकारेण अत्र कर्मपदस्य ज्ञानार्थं बहूनां पदार्थानां लिङ्गस्य ज्ञानम् आवश्यकम्. अतः तत्र सम्भ्रमः भवति. So this is the only place where a kartari prayoga would make more sense, where linga of the particular karma pada is not known. But in most of the other cases, the karmani prayoga is actually pretty simpler. But whether karmani prayoga is simpler or kartari prayoga is simpler, there is another takeaway message from over here, and this is a good point to stop for today. कर्मणि प्रयोग इति संस्कृतस्य वैभवम् अस्ति, संस्कृतस्य अलङ्कारः अस्ति. कर्मणि प्रयोग is a unique selling point, is a strength of Sanskrit. You don't see such a beautiful use of karmani prayoga in other languages. In English, we call it passive tense or passive voice. What is passive? Something that is not active, something that is not properly used or regularly used in the language. So अन्यासु भाषासु कर्मणि प्रयोगस्य तादृशं नैसर्गिकरूपेण, सरलरूपेण, सहजरूपेण, माधुर्येण प्रयोगः कृतः न दृश्यते. तादृशं शक्यमपि नास्ति. When you want to welcome somebody in Sanskrit, it is extremely natural to say agamyatam. That's a karmani prayoga. If you try to translate it into English, how weird it will look like. Let the coming be done by you. So आंग्ल भाषायां तत्र प्लीज कम, हिंदी भाषायाम् अपि आइए. सामान्य रूपेण कर्तरि प्रयोगः एव तत्र
साधुत्वं नो चेत् नैसर्गिकतां प्राप्नोति। परन्तु संस्कृते तादृशं नास्ति। The way the language is shaped, the karmani prayoga is actually more natural, more intuitive, and most importantly more beautiful prayoga of Sanskrit language. संस्कृतस्य कर्मणि प्रयोगः इति अलङ्कारः अस्ति, इति वैभवम् अस्ति। अन्यासु भाषासु कर्मणि प्रयोगस्य तादृशं प्रयोगः कृतः न दृश्यते यथा संस्कृते सम्भवति। अतः संस्कृतस्य छात्रैः अवश्यं कर्मणि प्रयोगस्य अध्ययनं, स्ववाक्ये अपि कर्मणि प्रयोगस्य एव प्राधान्येन प्रयोगः करणीयः इति मम मतम् अस्ति. This is not written in Bhashapaka book, but I am so impressed by this particular karmani prayoga in Sanskrit that I never miss an opportunity to tell this particular point. परन्तु अत्र अस्मिन् पाठे कः प्रयोगः सरलः इत्यस्मिन् विषये चिन्तनं कृतम् अस्ति. As you can see from the bullet points also, the takeaway message is that the karmani prayoga is definitely easier and one should definitely work towards cultivating it. अत्रैव भाषापाकः प्रथमः इत्यस्मिन् पुस्तके विद्यमानः 67तमः 68तमः च पाठः समाप्तः।